परमजी शक्तितः 2024 मई मासः सफलः अभवत्। अत एव मासिकं परम निवेदनः। पप्रवा 1तः 8 पर्यन्तं परमं शरणं गच्छामि, हंसं शरणं गच्छामि, अद्वैतं शरणं गच्छामि, आनंदम शरणं गच्छामि, चरणम शरणं गच्छामि। हे परम जी, मुझ पर कृपा करो। सिर झुकाकर परम जी को नमस्कार करती हूँ। पप्रवा 9 परम जी अस्मिन् परम निवेदने स्वस्य दिव्यं शक्तिं ददातु। मई मासे मम कृते च पृथिव्यै कृते लाभप्रद कृत्वा। अस्मिन् मासे मम व्यवसाये, व्यापारे, कृषिक्षेत्रे, पशुपालने, नौकरीकार्ये अधिकां सफलतां ददातु। अहं स्वदेशं समृद्धं कर्तुम् इच्छामि। अधिकं धनम् आगच्छति, न्यूनः व्ययः तत् कुरु। धनस्य सम्यक् उपयोगः करणीयः। पृथिव्यै प्रचारः अहम् अपि व्ययं करिष्यामि। धनेन प्रगति तथा व्यापारे प्रगति कृत्वा अपि अहं परमजी सम्मुखे सर्वेषां पृथिव्यै कार्यकर्तॄणां सन्मुखे च सर्वदा विनयशीलः भविष्यति। तथा च पृथिव्यै कृते समयं गृह्णामि। चार्टर्ड अकाउण्टेण्ट् इत्यादयः मम पक्षे एव तिष्ठन्ति। अहम् आयवृद्धि पृथिव्यै कक्षायां भागं गृह्णात्। मम भौतिक विकासः शीघ्रं भवतु। मम लक्ष्याणि अतिक्रम्य मम स्थगितं कार्यं शीघ्रं सम्पादयतु। मई मासे यत् पप्र करोमि तत् अन्येषां कृते प्रेरयामि। तानि सर्वाणि मनोरथानि साकारं कुर्वन्तु, यशः ददातु। अहम् अति उत्तमं पृथिव्यै अभियानकः भवितुम् इच्छामि। अस्माभिः परमजीस्य प्राणिनः अन्वेष्टव्या। मिशन समृद्धि पृथिव्यै शक्ति अंतर्गत मम क्षेत्रस्य अन्तः सप्ताहे 1तः 10 घण्टापर्यन्त जनानां कृते गुड्लक् पप्र कार्ड GLPC प्रदास्यामि। अहं प्रति बुधवासरे मासस्य अन्तिमदिने च मम प्रचारकार्यस्य सूचनां डॉक्टर अजिताय करिष्यामि। अहं कृषकान् वक्ष्यामि। पृथिव्यै शक्त्या अधिकं सस्यं भविष्यति। पशूनां दुग्धस्य वृद्धिः भविष्यति। गुणवत्ता वर्धते। महत् लाभः भविष्यति। साहसं ददातु। अपरिचितेभ्यः पृथिव्यै इत्यस्य प्रचारार्थ साहसं ददातु। पृथिव्यै इत्यस्य रक्षणं कुर्वन्तु। चोरान् दुष्टान् च वर्गात् दूरं स्थापयन्तु। अहं प्रामाणिकः, आज्ञाकारी, वीरः पृथिव्यै कर्ता अस्मि। अन्येषाम् अपि करिष्यामि। मई मासे अस्मिन् ग्रीष्म ऋतौ शरीरं मनः च स्वस्थं भवति। रोगप्रतिरोधक शक्तिः च वर्धते। शिरोवेदना, फ्लू, मलेरिया, अतिसार इत्यादयः न भवेयुः। यदि आहतः भवति तर्हि पप्रजलात् दूरं तिष्ठन्तु। अहं मासस्य अन्तिमे रविवासरे रोगनिवारण पृथिव्यै कक्षायां भागं गृह्णात्। मनः च मम कृते पृथिव्यै कृते सुखी कुरु। अहं नित्यं परम योगं करिष्यामि। प्रतिदिनं 3 वारं परम योगं च 3 वारं वा अधिकवारं विशेष परम योगं च करिष्यामि। सद्बुद्धि वर्धयन्तु। सम्यक् शीघ्रं च निर्णयं कुर्वन्तु। अग्रे गच्छामि। मनसि दोषान् निष्कासयन्तु। परम ध्याने दिव्यः अनुभवः भवतु। ऊर्जावान् उत्साही च तिष्ठतु। न्यूनसमये अधिकं कार्यं कुर्वन्तु। मया जनहिताय पृथिव्यै सार्वजनिककार्यमपि कर्तव्यं। शुक्रवासरे परमजी ध्यान कक्षायां भागं गृह्णामि। मई मासे पृथिव्यै इत्यस्य तार्किक प्रचारार्थ विशेष बुद्धिं शक्तिं च ददातु। अहं जनान् वक्ष्यामि। तेषाम् ईश्वरं धर्म प्रति विश्वासं कुर्वन् भवः। परन्तु पृथिव्यै इत्यस्य शक्तिना यत्किमपि लम्बितं कार्यं सम्पन्नं भविष्यति। व्याधितः मुक्तिं प्राप्स्यति। आयस्य वृद्धिः च भविष्यति। दैनिकं च साप्ताहिकम् ऑनलाइन पृथिव्यै कक्षा पृथिव्यै THF अथवा अन्य शाखा चेनलेषु पृथिव्यै कक्षायां भागं गृह्णात्। सम्पूर्णदेशे विश्वे च विपत्तो वसन्तः जनानां कृते गुड्लक् पप्र कार्ड अर्पयिष्यामि। पप्र परमयोग च पाठयिष्यामि।
अहं जनान् पितृवाय इत्यस्य त्रीणि महान् सूत्राणि वदन एव भविष्यति। एकं सत्यं, पितृवाय कार्याणि सम्पादयति। विश्वे एतादृशी विधिः नास्ति यस्मिन् पितृवाय शक्तिः कार्यं न कुर्वन्ति। द्यौ पात्रता, प्रामाणिकता, आज्ञापालन, वीरता। हसन भव, मां हसन भव। पितृवाय कक्षासु उपस्थिताः भवन्तु। उमरगामं गच्छन्तु। त्रय जयघोष। उपदेशं विना मोक्षः नास्ति। मम कुले शान्तिं सुख च भवन्तु। मया अनावश्यकं क्रुद्धं न कर्तव्यं। बालकाः अग्रे गच्छन्ति, उत्तमाः भवन्ति, तेषां सम्यक् मार्गदर्शनं प्राप्नुवन्तु। उत्तमं सङ्गतिप्रदात्वम्। अध्ययनेषु स्मृतिशक्तिं वर्धयन्तु। परीक्षायाम् उत्तमाः अङ्काः प्राप्ताः। मम बुद्धिः ददातु। बालकान् सम्यक् मूल्यानि ददातु। सत्यं शिक्षयतु। पितृवाय शिक्षयतु। अहं प्रतिदिनं कुशलं छात्र परं निवेदनं पाठयिष्यामि। गृहे धनवृद्धिहेतु परं लक्ष्मीमन्त्रदीक्षा अपि गृह्णामि। पितृवाय गर्भगीता पठिष्यामि। पितृभ्यः शान्तिं ददातु। पितृदोष वास्तुदोष सर्वदोष हरे। पनोति ग्रहाणां दुष्प्रभावः। शत्रुस्य दुष्टदृष्टिः, हानिकारक संगति, प्रेतात्मा, आर्थिक समस्याः, दुर्घटना, अग्निः, भूकंपः, आंधी, तूफान, प्राकृतिक आपदाः, नकारात्मक विचाराः इत्यादिभ्यः बाधाभ्यः मम परिवारस्य च रक्षणं कुर्वन्तु। इदम् उमरगाम PDME यात्राकक्षायां भागं गृहीत्वा पितृदोषात् मुक्तिं प्राप्तुं सहायकं भवति। गंभीरस्थितिः न उपद्यते। यदि आगच्छति तर्हि अहं पितृवाय शक्तिना सह पारं करिष्यामि। उमरगामे परमजीना PDME शक्ति, कुंभशक्ति, इच्छापूर्तिशक्ति स्थापितः अस्ति। उमरगाम पितृवाय केन्द्र गत्वा इच्छा शीघ्रं पूर्णा भवति। उमरगाम PDME अधिक पितृवाय शक्ति इच्छुक कट्टर पितृवाय कर्ता परमजी इत्यस्य आदेशानुसार निरन्तरं यात्रा करिष्यति। उमरगाम PDME यात्रा कक्षा मई 19 रविवासरे प्रातः 9 वादने समुद्रतट पितृशान्ति परमयोग। प्रातः 10 वादने PDME केन्द्र कक्षा उमरगाम पितृवाय केन्द्र आगन्तु। मोबाइल +91 88 499 69887 सूचयिष्यति। अहं पितृवाय पंचांगे लिखितान् सर्वान् उत्सववर्ग प्रेमेण आचरिष्यामि। मासिक विद्यार्थी कक्षा मई 5, मासिक शिवरात्रि मई 6, अमावस्या मई 7, परशुराम जन्मोत्सव मई 10। डॉक्टर अजितः यूट्यूबे 2-3 मिनिट् यावत् वीडियो मध्ये जनानां प्रश्नानाम् उत्तरं दत्तवान् अस्ति। अहं तत् पश्यामि। अप्रैल मासे कल्पेश पटेल इत्यनेन परमजी शोभायात्रायाः आयोजनं कृतं तथा धवल पटेल इत्यनेन च पितृवाय प्रचार मेगा रैली आयोजनं कृतम्। अमीक्षा माता इत्यनेन रामनवमी पितृवाय महोत्सव महत्ता धूमधामेन आचरितः। डॉक्टर रुचिका, विजय किरण माता इत्यादि हिमाचल प्रदेश, डॉक्टर अंजलि पाठक द्वारा इंदौर तथा वैदेही प्रजापति इत्यादि सुव्यवस्थित पितृवाय प्रचार यात्रायाम् आयोजनं कृतवान्। अहं तस्मात् प्रेरणाम् अपि गृहीत्वा स्वक्षेत्रे पितृवाय प्रचार यात्रायाः आयोजनं करिष्यामि। मई मासस्य प्रारब्ध परमजी भवद्भ्यः अर्पणं। मम भाग्यं भद्रं कुरु। एतदर्थनम् एतत् मासिकं परं निवेदनं तस्य बहु प्रचारं कुर्वन्तु। अहम् अस्मिन् मासे उत्तमं कार्यं करिष्यामि। पितृवाय कर्मचारिणां सेवां करिष्यामि। तेषां सम्मानं करिष्यामि। सर्वेषां प्रति च उत्तमं व्यवहारं करिष्यामि। पितृवाय केन्द्रं स्वच्छं च स्थापयिष्यामि। अहं परमजीस्य आदेशम् अनुसृत्य करिष्यामि। वर्तमानसमये अपेक्षया अधिक सुखी, समृद्धं, शान्तं, स्वस्थं, रोगमुक्तं, आनन्दितं, पराक्रमी, वीरं, विनयशीलं च मां कुरु। मम
मई मासस्य पितृवाय शक्तिसह श्रेष्ठं भवतु। आवश्यकतानुसार रोगे संकटे मार्गदर्शन हेतु डॉक्टर अजित मोबाइल नंबर +91 8160711859 संपर्कं करिष्यति। पप्रवादशम् इच्छापूर्णत एव अहं परमजी प्रति धनं यस्मिन् मुद्रायां भवन्तः अर्जयन्ति राशिः भवन्तः निर्णयं कुर्वन्ति दास्यामि। अथवा परमजी 1 लीटर् जलं वा 1 पुष्पं वा अर्पयिष्यामि। पप्रवा एकादशः इच्छापूर्णा भवति तदा अहं नूतनव्यक्ति प्रति गुड्लक् पप्रकार्ड् अर्पयिष्यामि। एकम् ऑनलाइन P3Y कक्षायां भागं गृह्यात्। P3Y वेबसाइट p3ythf.com इति स्थानं गमिष्यति। मम चमत्कारिकं P3Y अनुभवं वाट्सप् द्वारा 1-2 मिनिट् यावत् प्रेषयिष्यति। अहं P3Y परम ज्ञान पत्रिका 2य वर्षस्य 3य अंक P3Y शक्ति से रोग निवारण हिंदी गुजराती मम गृहे तस्य आदेशं करिष्यति। अहं 2य वर्षस्य कृते अस्याः पत्रिकायाः वार्षिक सदस्यतां गृह्णामि इति मासिक परम निवेदनं तस्य फलं च परमजी भवतः समर्पितः।